महाभारतम्। ऊर्वश्याः शापः। शिवस्य दर्शनं करोतु इति सूचनां दत्त्वा इन्द्रः ततः यदा अदृश्यः अभवत् तदा अर्जुनः शिवस्य आराधनं करिष्यामि इति निर्णीय ततः अग्रे गतवान्। सः एकं सुमनोहरं वनं दृष्टवान्। तस्मिन् वने वातावरणम् अपि बहु सम्यक् आसीत्। शिवम् उद्दिश्य तपः कर्तुम् एतदेव अत्युत्तमं स्थानम् इति अर्जुनः निर्णीतवान्। ततः अर्जुनः जटां धृत्वा वल्कलवस्त्रधारी सन् चतुर्मासपर्यन्तं तपः कृतवान्। अर्जुनात् अग्निः जन्मः प्राप्य वनं सर्वं दग्धुम् उद्युक्तः अभवत्। तद्दृष्ट्वा तस्मिन् वने वसन्तः ऋषिमुनयः सर्वे शिवं दृष्ट्वा अर्जुनस्य अपेक्षां सम्पूर्य तस्य तपसः समाप्तिं करोतु कृपया इति प्रार्थितवन्तः। तदा शिवः तान् उद्दिश्य अर्जुनस्य अपेक्षाम् अहं पूरयिष्यामि, अतः अलम्भयेन इति उक्तवान्। मुनीनां गमनानन्तरं शिवः किरातवेषं धृतवान्। पार्वती अपि किरातवेषं धृतवती। तस्य गणीयाः अपि योग्यवेषं धृतवन्तः। सर्वे मिलित्वा अर्जुनः यस्मिन् वने तपः कुर्वन् आसीत् तस्मिन् एव वने भ्रमणम् आरब्धवन्तः। तदा मूकः इति कश्चन राक्षसः वराहस्य रूपं धृत्वा अर्जुनं मारयितुं सन्नद्धः अभवत्। तपसः भङ्गतः कुपितः अर्जुनः धनुः स्वीकृत्य तं वराहं मारयितुं प्रयत्नं कृतवान्। तावती काले किरातवेषधारी शिवः अर्जुनम् उद्दिश्य भोः, अहं तं वराहं मारयामि, भवान् तस्मिन् बाणप्रयोगं मा करोतु इति उक्तवान्। अर्जुनः किरातस्य वचने आदरम् अप्रदर्शयन् तं वराहम् उद्दिश्य बाणं प्रयुक्तवान्। किरातः अपि वराहम् उद्दिश्य बाणं प्रयुक्तवान्। उभयोः अपि बाणयोः प्रहारं प्राप्य नितरां व्रणितः वराहः स्वराक्षसरूपं धृत्वा अधः पतितवान्, तत्रैव प्राणान् त्यक्तवान् च। तदा अर्जुनः किरातम् उद्दिश्य भवान् कः? अस्मिन् निर्जनप्रदेशे भवान् स्त्रिया सह किमर्थम् अटन् अस्ति? मां मारयितुम् उद्युक्तस्य राक्षसस्य मारणसमये भवान् किमर्थं बाणं प्रयुक्तवान्? कः एषः व्यवहारः भवतः? एषः व्याधस्य धर्मः न इति उक्तवान्। किरातवेषधारी शिवः तस्य कथनं श्रुत्वा हसन् मम कुलगोत्रादिकं भवते किमर्थम् आवश्यकम्? मया अत्र किं क्रियते इत्यत्र भवतः जिज्ञासा किमर्थम्? निर्जनप्रदेशे अस्मिन् वने भवान् किमर्थमस्ति? भवान् सुकुमारः नागरिकः इव दृश्यते। वराहे अहम् एव आदौ बाणं प्रयुक्तवान्। मम बाणप्रहारेण व्रणिते तस्मिन् भवान् अपि बाणं प्रयुक्तवान्। किम् एतेन बलप्रदर्शनेन अहङ्कारेण मां निन्दति अपि खलु भवान्? भवान् शक्तिमान् चेत् मया सह युद्धं करोतु तावत् इति वदन् अर्जुनस्य कोपं वर्धितवान्। अर्जुनः कोपेन किरातस्य उपरि बाणप्रयोगं कृतवान्, परन्तु किरातः तान् तृणाय मन्यमानः एते बाणाः वा? इतोपि उत्तमाः बाणाः किं भवत्सकाशे न सन्ति? इतोपि समर्थतया युद्धं कर्तुं किं भवान् न शक्नोति? इति उपहासपूर्वकं पृष्टवान्। अमोघानि अस्त्राणि अपि तृणीकृत्य युद्धं कुर्वन्तं किरातं दृष्टवतः अर्जुनस्य मनसि सन्देहः उत्पन्नः यत् एषः महावेषधारी कश्चित् महापुरुषः एव स्यात् इति। एषः सामान्यः किरातः यदि स्यात् तर्हि एतावती काले पलायनं कृतवान् स्यात् इति चिन्तयन् सः किरातम् अभिलक्ष्य बाणवृष्टिम् एव कृतवान्। निरन्तरं बाणप्रयोगात् अर्जुनस्य अक्षयतूणीरः अपि रिक्तः अभवत्। अग्निदेवस्य प्रसादतः प्राप्तः अक्षयतूणीरः अपि यदा बाणरहितः जातः तदा अर्जुनस्य सन्देहः दृढः अभवत्।
अन्ते सः गाण्डीवस्य तीक्ष्णभागेन किरातं मारयितुम् उद्युक्तः अभवत्। तत्क्षणे एव गाण्डीवम् अपि अदृश्यं जातम्। अर्जुनः खड्गेन प्रहर्तुं प्रयत्नं कृतवान्, किन्तु खड्गः एव खण्डशः भग्नः अभवत्। एवम् अर्जुनः निरायुधः अभवत्। तथापि अक्षीणोत्साहः सः किरातम् उद्दिश्य वृक्षस्य शाखां शिलाखण्डं च क्षिप्तवान्। अर्जुनस्य सर्वविधप्रयत्नेन अपि किरातः किञ्चिदपि विचलितः न जातः। अन्ते नितरां क्रुद्धः अर्जुनः किरातं मुष्ट्या ताडयितुम् उद्युक्तः अभवत्। किरातः अपि अर्जुनं ताडितवान्। किरातस्य ताडनेन अर्जुनः मूर्छितः अभवत्। अल्पे एव काले सचेतनां गतः सः उत्थाय स्नानं कृत्वा मृत्तिकया कृतस्य शिवलिङ्गस्य उपरि पुष्पमालां स्थापयित्वा किरातं दृष्टवान्। शिवलिङ्गस्य उपरि स्थापिता पुष्पमाला किरातस्य कण्ठे विराजते स्म। एतत् दृष्टवतः अर्जुनस्य आश्चर्यं सन्तोषः च अभवत्। एतावत्पर्यन्तं शिवेन सह एव अहं युद्धं कृतवान् आसम् इति ज्ञात्वा अर्जुनः शिवं साष्टाङ्गं नमस्कृत्य स्तोत्रम् आरब्धवान्। तदा शिवः अर्जुन, भवादृशः शूरः त्रिलोक्याम् अपि अन्यः नास्ति। भवतः भक्तिं दृष्ट्वा अहं नितरां सन्तुष्टः अस्मि। मम दिव्यास्त्रं भवते ददामि। तत्प्रयोक्तुं प्रतिस्वीकर्तुं च भवान् एव अर्हः। अस्त्रस्य महिम्ना एव भवान् शत्रुं जेतुं शक्नोति इति उक्तवान्। अर्जुनः शिवं क्षमां याचितवान्। तदा शिवः अर्जुनं दृढम् आलिङ्ग्य, अर्जुन, पूर्वजन्मनि भवान् नरः नाम कश्चित् मुनिः आसीत्। अनेकानि वर्षाणि यावत् भवान् नारायणः च बदरिकाश्रमे तपः कृतवन्तौ। भवन्तौ उभौ अपि मिलित्वा अनेकान् दुष्टान् मारयित्वा इन्द्रपदवीं रक्षितवन्तौ। अतः इदानीं भवान् यत् इच्छति तत् प्रार्थयतु, तत् अहं दास्यामि इति उक्तवान्। महेश्वर, भीष्मेण, द्रोणेन, कर्णेन, दुर्योधनेन च सह मया युद्धं करणीयं भवेत्। तान् महावीरान् जेतुं मह्यं पाशुपतास्त्रं ब्रह्मास्त्रं च ददातु कृपया इति अर्जुनः शिवं प्रार्थितवान्। तदा शिवः अर्जुनं पाशुपतास्त्रस्य प्रयोगम् उपसंहारं च मन्त्रसहितं बोधितवान्। अर्जुनस्य गाण्डीवम् अक्षयतूणीरं च प्रत्यर्प्य पार्वत्या सह ततः अदृश्यः अभवत् च। अपूर्वस्य पाशुपतास्त्रस्य प्राप्त्या अर्जुनः नितरां सन्तुष्टः आसीत्। शिवस्य दर्शनेन स्पर्शनेन च मम शरीरं पवित्रम् अभवत् इति सः चिन्तितवान्। तावती काले लोकपालकाः इन्द्रः, यमः, वरुणः, कुबेरः च पत्नीभिः सह तत्र आगतवन्तः। तेषु एकैकः अपि अर्जुनाय एकैकम् अस्त्रं दत्तवान्। इन्द्रः अर्जुनं स्वर्गं प्रति आमन्त्र्य तत्र भवते दिव्यास्त्राणि दास्यामि इति उक्तवान्। किञ्चित् समयानन्तरम् अर्जुनाय इन्द्रस्य रथः अपि आगतः। रथस्य सारथिः मातलिः, अर्जुन, भवतः कृते इन्द्रः रथं प्रेषितवान् अस्ति। सः देवैः, गन्धर्वैः, अप्सरोभिः च सह सभायां तिष्ठन् भवतः आगमनस्य निरीक्षां कुर्वन् अस्ति इति उक्तवान्। इन्द्रस्य रथस्य आरोहणं दूरे तिष्ठतु नाम तस्य रथस्य स्पर्शं कर्तुं वा मम अर्हता स्यात् वा इति अर्जुनः क्षणकालं चिन्तितवान्। अन्ते इन्द्रस्य आह्वानं स्मरन् सः रथम् आरूढवान्। रथः आकाशे डयमानः सिद्धमार्गस्य द्वारा गच्छन् आसीत्। मार्गे स्वयंप्रकाशिनः राजऋषयः, युद्धे मृताः शूराः, सिद्धाः, गन्धर्वाः, अप्सरासः च दृश्यन्ते स्म।
मातलिः मार्गे दृष्टस्य एकैकस्य अपि जीवनचरित्रं विस्तरेण अर्जुनं वदति स्म। किञ्चित् कालाभ्यन्तरे अर्जुनः अमरावतीनगरं दृष्टवान्। नगरस्य बहिर्भागे द्वारस्य उपरि उन्नतं शिखरम् आसीत्। तद् दृष्टवतः अर्जुनस्य महान् सन्तोषः जातः। नगरस्य अन्तर्भागे नन्दनवने अप्सरसः विहरन्ति स्म। यदा रथः अमरावतीनगरं प्रविष्टः तदा सर्वे देवाः इन्द्रस्य आज्ञानुसारेण अर्जुनस्य स्वागतं कर्तुम् आगतवन्तः। गन्धर्वाः सिद्धाः च अर्जुनस्य पुरतः आगत्य मङ्गलघोषं कृतवन्तः। नारदप्रभृतयः देवाः अर्जुनस्य आशीर्वादं कृतवन्तः। अर्जुनः सर्वान् मण्डपान् अतिक्रम्य देवेन्द्रस्य सभां सुधर्मां प्रविष्टवान्। तत्र सभायां देवेन्द्रः सिंहासने विराजते स्म। तं परितः स्थिताः गन्धर्वाः तस्य स्तुतिं कुर्वन्तः आसन्। वेदघोषाः श्रूयन्ते स्म। तस्यां सभायां सिद्धाः, चारणाः, मरुतः, विश्वेदेवाः, आदित्याः, वसवः, रुद्राः, ब्राह्मणाः, ऋषयः, राजर्षयः च आसन्। इन्द्रस्य शिरसः उपरि श्वेतच्छत्रम् आसीत्। तम् उभयतः स्थिताः देवाः चामरेण विजयन्ति स्म। अर्जुनः इन्द्रस्य समीपं गत्वा प्रणामं कृतवान्। इन्द्रः तम् आलिङ्ग्य सिंहासने उपवेशितवान्। इन्द्रः स्वपुत्रम् अर्जुनं दृष्ट्वा अत्यन्तं सन्तोषम् अनुभूतवान्। नारदः वीणां वादितवान्, तम्बुरुः गीतवान्, अप्सरसः नृत्यं कृतवत्यः। तदनन्तरं देवाः अर्जुनाय अर्घ्यपाद्यादिकं दत्त्वा तं सुन्दरम् अतिथिगृहं नीतवन्तः। अर्जुनः स्वर्गे बहुकालं यावत् स्थित्वा देवास्त्राणां प्रयोगम् उपसंहारं च सम्पूर्णतया ज्ञातवान्। एतस्मिन् एव समये इन्द्रः चित्रसेनस्य द्वारा अर्जुनं नृत्यं सङ्गीतं च पाठितवान्। अर्जुनः स्वर्गे तिष्ठन् अपि वने विद्यमानानां भ्रातॄणां मातुः च स्मरणं पुनः पुनः प्राप्नुवन् मनसि एव दुःखम् अनुभवति स्म। अर्जुनस्य ऊर्वश्याम् अनुरागः अस्ति इति अन्यथा चिन्तितवान् इन्द्रः कदाचित् चित्रसेनम् आहूय, चित्रसेन, अर्जुनस्य अपेक्षा पूरणीया इति ऊर्वशीं वदतु इति उक्तवान्। चित्रसेनः ऊर्वशीं तथैव उक्तवान्। सा इन्द्रस्य आज्ञां पालयितुं पूर्णिमायां रात्रौ अर्जुनेन यत्र वासः कृतः तम् अतिथिगृहं गतवती। सम्यक् अलङ्कारं कृत्वा रात्रौ अतिथिगृहम् आगतवतीम् ऊर्वशीं दृष्ट्वा अर्जुनः भीत्या, देवी, भवत्याः आगमनं किमर्थम्? मत्तः किमपि साहाय्यम् आवश्यकं वा? इति पृच्छन् भक्त्या तां नमस्कृतवान्। तदा ऊर्वशी आगमनस्य उद्देश्यम् उक्तवती। तत् श्रुत्वा अर्जुनः नारायण नारायण इति वदन् कर्णौ गृहीत्वा, अम्ब, भवती मम मातृसमाना, शचीदेवी समाना च अस्ति। अस्माकं मूलपुरुषस्य पुरूरवसः पत्नी भवति। अतः अहं भवतीं मातृसमानम् एव पश्यामि सर्वदा अपि इति उक्तवान्। तदा ऊर्वशी, सुन्दरांग अर्जुन, अस्मिन् लोके अस्माकं पद्धतयः भिन्नाः। भूलोके भवतां पद्धतयः एव भिन्नाः भवन्ति। अतः सन्देहं त्यक्त्वा मम अपेक्षां पूरयतु इति उक्तवती। अर्जुनः, अम्ब, भवन्तः देवाः, भवन्तः किमपि कुर्वन्ति चेदपि तत् दोषत्वेन न परिगण्यते। परन्तु अहं मानवः, अतः भवद्भिः यथा क्रियते तथा कर्तुम् अहं न शक्नोमि। अन्यच्च भवती मम मातृसमाना अस्ति। मयि अन्यथा भावं परित्यज्य
मां भवत्याः पुत्रम् इव परिगणयतु इति प्रार्थितवान्। आशाभङ्गः यदा अभवत् तदा ऊर्वश्याः कोपः आगतः। सा अर्जुनम् उद्दिश्य, अत्र शृणोतु, अहम् एका स्त्री, स्वेच्छया भवन्तम् इष्टवती, परन्तु भवान् मां तिरस्कृतवान्, अतः भवान् नपुंसकः भवतु इति शापं ददामि। भीरुः इव अन्तःपुरस्य स्त्रीभिः सह क्रीडया नाट्येन च कालायापनं कुर्वन् भवतु भवान् इति शप्त्वा ततः निर्गतवती। अर्जुनः रात्रिं कथञ्चित् यापयित्वा प्रातःकाले चित्रसेनस्य आगमनस्य अनुक्षणं रात्रौ प्रवृत्तं समग्रं निवेदितवान्। प्रवृत्तं सर्वं चित्रसेनस्य द्वारा श्रुत्वा इन्द्रः अर्जुनस्य समीपम् आगत्य, अर्जुन, भवान् एतावत् संयमशीलः इति न चिन्तितवान् आसम्। अलङ्गतस्य विषये चिन्तनेन त्यज ऊर्वश्याः शापात् भयं मास्तु। भवान् अग्रे एकवर्षं यावत् अज्ञातवासं करिष्यति खलु, तदा एतं शापम् अनुभवतु। तेन भवतः लाभः एव भविष्यति, तस्मात् भवतः शापविमोचनम् अपि भविष्यति इति उक्तवान्। इन्द्रस्य वचनेन अर्जुनस्य सन्तोषः अभवत्। सः चित्रसेनेन सह स्वर्गे विहरन् कालं यापितवान्। अनुवर्तते।